ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇಂದು ಪಂಚಮಿ. ಈ ಪಂಚಮಿಯು ತುಂಬಾ ವಿಶೇಷವಾದದ್ದು. ಏಕೆಂದರೆ ಈ ಪಂಚಮಿಯಂದು ಶುಭಯೋಗ ಹಾಗೂ ಶುಕ್ಲಯೋಗಗಳ ಸಂಯೋಗವಾಗಿದೆ. ಈ ಶುಭ ಪಂಚಮಿಯಂದು ನಾವು ಶ್ರೀ ಗರುಡ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಗರುಡ ಅಷ್ಟೋತ್ತರ ಶತನಾಮ ಮಂತ್ರ ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಹೇಳಿದ್ದು ಸಾಕ್ಷಾತ್ ಶಿವದೇವರೇ. ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಯಾವ ಭಕ್ತರು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ತಲಾ 108 ಬಾರಿ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡುತ್ತಾರೋ ಅವರಿಗೆ ಶ್ರೀ, ಅಂದರೆ ಸಿರಿ ಸಂಪತ್ತು ದೊರೆಯುತ್ತದೆ. ಎಲ್ಲಾ ರೀತಿಯ ನಾಗದೋಷಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ, ದುಃಖ ದುಮ್ಮಾನಗಳು ನಾಶವಾಗುತ್ತವೆ, ದುಷ್ಟಶಕ್ತಿಗಳು ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ಮಾನಸಿಕ ಶಾಂತಿ ದೊರೆಯುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಮಧುಮೇಹ ಇರುವವರು ಈ ಅತ್ಯಂತ ಸರಳ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಕಾಲು ಚಮಚ ಮೆಂತೆ ಕಾಳುಗಳನ್ನು ತೆಗೆದುಕೊಂಡು ಅದನ್ನು ರಾತ್ರಿ ನೀರಿನಲ್ಲಿ ನೆನೆ ಹಾಕಿ. ಬೆಳಿಗ್ಗೆ ಎದ್ದ ತಕ್ಷಣ ನೆನೆಸಿರುವ ನೀರನ್ನು ಮಾತ್ರ ಕುಡಿಯಿರಿ. ಉಳಿದ ಮೆಂತೆ ಕಾಳುಗಳನ್ನು ಅಡಿಗೆಯಲ್ಲಿ ಉಪಯೋಗಿಸಬಹುದು. ಹೀಗೆ ಪ್ರತಿದಿನ ಮಾಡುವುದರಿಂದ ರಕ್ತದಲ್ಲಿ ಸಕ್ಕರೆಯ ಅಂಶ ಏರುಪೇರಾಗುವುದಿಲ್ಲ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ "ಓಂ ಶ್ರೀ ಗರುಡ ದೇವಾಯ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. चक्रपाणिधरः श्रीमान् नागारिर्नागभूषणः सप्तछन्दोमयः पक्षिः सुरासुरसुपूजितः। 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 चक्रपाणिधरः श्रीमान् नागारिर्नागभूषणः। सप्तछन्दोमयः पक्षिः सुरासुरसुपूजितः। चक्रपाणिधरः श्रीमानागारिर्नागभूषणः। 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 सप्तछन्दोमयः पक्षिः सुरासुरसुपूजितः। चक्रपाणिधरः श्रीमान् नागारिर्नागभूषणः। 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 सप्तछन्दोमयः पक्षिः सुरासुरसुपूजितः। चक्रपाणिधरः श्रीमानागारिर्नागभूषणः। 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 सप्तछन्दोमयः पक्षिः सुरासुरसुपूजितः।